नृतभद्रमक्रन्सीदन्तु गोष्ठेरणयन्त्वस्मे प्रजावातीः पुरुरूपा इह स्युरिन्द्राय पूर्वीरुषसो दुहानाः इन्द्रो यज्वाने प्रृणते चाशिक्षत्युपे दादाति न स्वम् मूषायति भूयो ओभूयो रयिनिदस्य वर्धयन्नभिन्नेऽखिल्ये निदाति देवयुम् न ता नाशन्ति रदाभाति तस्कारो नासा आ मामित्रोऽव्यथिरादाधर्षति देवांश्चयाभिर्यजाते तदा आदि तजोगित्ताभिः सचते गोपातिः नता अर्वा आ रेणुकाकाकाटो अश्मृतेन संस्कृतत्रमुपायन्ति ता अभि उरुगायमभायन्तस्य ता मर्तस्य विचारन्ति यज्वानः गावो भगो गाव इन्द्रो ओमे अच्छान् गावः सोमस्य प्रथमस्या भक्षः माया गावः स इन्द्रा इच्छामी धृदा मगासाचिदिन्द्रम् यूयङ्गा आवोमेद यथा कृषञ्चीदस्वीरञ्चित्तृणुथा सुप्रतीकम् भद्रम् गृहम् तृणुथ भद्रवाचो बृहद् उच्यते सभासु प्रजावाती सूयवासंविशन्ति शुद्धा अपः सुप्रपाणेऽपिबन्ती मा वस्त्रेन ईशतमाघशम् सः परी वोहेति रुद्रस्यावृच्याः उपेदमुपपर्चानवासु गोषुपापृच्यताम् उपारर्षभस्य वीर्ये ओ